श्रीमद्वाल्मीकि रामायणम् अरण्यकाण्डं षड्विंशः सर्गः। स्वसेनाक्षयात् कुपितो दूषणः पञ्चसाहस्रराक्षसै रामम् अभियाति। रामेण सेनापतित्रयसहितदूषणे निहते द्वादशाभिः सेनाध्यक्षैर्युतः करो रामम् अभियाति। तेषामपि च सैनिकानां नाशे स्वयमेव रामम् अभिपतति। दूषणस्तु स्वकं सैन्यं हन्यमानं विलोक्य च सन्दिदेश महाबाहुर्भीमवेगान् दुरासदान् राक्षसान् पञ्चसाहस्रान् समरेष्वनि वर्तिनः। ते शूलैः पट्टिषैः खड्गैः शीलवर्षैर्द्रुमैरपि शरवर्षैरविच्छिन्नं ववर्षुस्तं समन्ततः। तद्ब्रह्माणां शिलानां च वर्षं प्राणहरं महत् प्रतिजग्राह धर्मात्मा राघवस्तीक्ष्णसायकैः। प्रतिगृह्य च तद् वर्षे निमीलित इवर्षभः। रामः क्रोधं परं लेभे वधार्थं सर्वरक्षसां ततः क्रोधसमाविष्टः प्रदीप्त इव तेजसा शरैरभ्यहिरत् सैन्यं सर्वतः सह दूषणम्। ततः सेनापतिः क्रुद्धो दूषणशत्रुदूषणः शरैरशनि कल्पैस्तं राघवं समवारयत्। ततो रामः सुसंक्रुद्धः क्षरेणास्य महर्धनुः निच्छेदसमरे वीरश्चतुर्भिश्चतुरोहयान् हत्वा चाश्वान्तशरैः तीक्ष्णैर अर्धचन्द्रेण सारतेः शिरो जगार तद्रक्षास् त्रिभिर्विव्याधर वक्षसि। सचिन्न धन्वा विरतो हताश्वो हतसारथिः जग्राह गिरिशृङ्गाभं परिघं रोमहर्षणम् वेष्टितं काञ्चनैः पट्टैः देवसैन्याभिमर्दनम् आयसैः शङ्कुभिस्तीक्ष्णैः कीर्णं परवसोक्षितं वज्राशनि समस्पर्शं परगोपुरधारणं स्तम्महोरगसङ्काशं प्रबृह्य परिघम्रणे दूषणोऽभ्यपतद्रामं क्रूरकर्मा निशाचरः। तस्याभिपतमानस्य दूषणस्य च राघवः द्वाभ्यां शराभ्यां चिच्छेद सहस्ताभरणौ भुजौ भ्रष्टस्तस्य महाकायः पपातरणमूर्धनि परिगश्चिन्नहस्तस्य शक्रध्वज इवाग्रतः कराभ्यां च विकीर्णाभ्यां पपात भुवि दूषणः। विषाणाभ्यां विशीर्णाभ्यां मनस्वीव महागजः दृष्ट्वा तं पतितं भूमौ दूषणं निहतं रणे साधु साद्विति काकुत्स्थं सर्वभूतान्यपूजयन्। एतस्मिन्नन्तरे क्रुद्धास्त्रयः सेनाग्रयायिनः संहत्याभ्य द्रवन्त रामं मृत्युपाशावपाशिताः। महाकपालस्थूलाक्षः प्रमाती च महाबलः महाकपालो विपुलं शूलमुद्यम्य राक्षसः। स्थूलाक्षः पट्टिषं गृह्य प्रमाती च परध्वदं दृष्ट्वैवापतत्सन्तास्तु राघवः सायकैः क्षितैः तीक्ष्णाग्रैः प्रतिजग्राह सम्प्राप्तानतिथीनिव। महाकपालस्य शिशिष चिच्छेद रघुनन्दनः असङ्ख्येयैस्तु वानैः
वानौघैः प्रममात प्रमातिनं स्थूलाक्षस्याक्षिणी स्थूले पूरयामास सायकैः सपपात हतो भूमौ विटपीव महाद्रुव महाद्रुमः दूषणस्यानुगान् पञ्च सहस्रान् कुपितस्क्षणं हत्वा तु पञ्चसाहस्रैरनयद्य महामसादनं दूषणं निहतं श्रुत्वा तस्य चैव पदानुगान् व्याधिदेशखरक्रुद्धः सेनाध्यक्षान् महाबलान् अयं विनिहतः सङ्ख्ये दूषणः समदानुगः महत्या सेनया सार्धं युद्ध्वा रामं कुमानुषं शस्त्रैर्नानाविधाकारैर्हनध्वं सर्वराक्षसाः एवमुक्त्वा करक्रुद्धो राममेवाभिदुद्रुवे शेनगामी पृथुग्रीवो यज्ञशत्रुर्विहङ्गत् विहङ्गमः दुर्जयः करवीराक्षः परुषः कालकार्मुकः हेममाली महामाली सर्पास्यो रुधिराशनः द्वादशैते महावीर्या बलाध्यक्षाः स सैनिकाः राममेवाभ्यधावन्त विसृजन्त शरोत्तमान् ततः पावकसङ्काशै हेमवज्रविभूषितैः जङ्गानशेषं तेजस्वी तस्य सैन्यस्य सायकैः रुक्मपुङ्का विशिकाः सधूमा इव पावकाः निजघ्नुस्तानि रक्षांसि वज्रा इव महाद्रुमान् रक्षसां तु शतं रामः शतेनैकेन कर्णिना सहस्रं तु सहस्रेण जघानरणमूर्धनि तैर्भिन्नवर्माभरणान् छिन्नभिन्नशरासनाः निपेतुः शोणिता दिग्धा धरण्यां रजनीचरा तैर्मुक्तकेशैः समरे पतितैः शोणितोक्षितैः विस्तीर्णा वसुधा कृत्स्ना महावेदिः कुशैरिव तत्क्षणे तु महाघोरं वनं निहत राक्षसं बभूव निरयप्रख्यं मांसशोणितकर्दनं चतुर्दशसहस्राणि रक्षसां भीमकर्मणां हतान्येकेन रामेण मानुषेण पदातिना तस्य सैन्यस्य सर्वस्य करशिशो महारथः राक्षसस्त्रिशिराश्चैव रामश्च रिपुसूदनः शेषा हता महावीर्या राक्षसारणमूर्धनी घोरा दुर्विषः सर्वे लक्ष्मणस्य अग्रजेन ते ततस्तु तद्भीमबलं महाहवे समीक्ष्य धर्मेण हतं बलीयसा रथेन रामं महता करस्ततः समास सादेन्द्र इवोद्यता शनिः इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे षड्विंशः सर्गः।